ओम पूर्णमात्रमादाय ओम ओम पूर्णमात्रमादाय अपरेणाग्नि पवित्रेदांत्रमग्रापानि उदग्रापवित्रा विद्रुत्पया मुखस्ममुद्रुत्या ओम कासममुद्रुत्या ओम ओम मुखसममुद्रुत्या ओम समप्राणेत्रोत्राग्निदर्पे सदायत्वधर्मये प्रचार्य ओम अग्नेनय सुभदाराय अस्मानि विश्वानि देवा वैनानि विद्वान् ओम अग्नेनय सुभदाराय अस्मानि विश्वानि देवा वैनानि विद्वान् योद्धस्मज्जुह्राणमेनो भूयिष्ठान्ते नमोक्तिं विदेम प्रवशुक्राय भानवे भरद्वोहम् अहवञ्चमाग्नय सुपोदम् यो दैवानि मानुषाजुगन्तर् विश्वानि विद्मना जिगते अच्छागिरो मतयो देवयन्तिरग्निं यन्ति द्रविणं भिक्षमानाः सुसन्दृशोकं सुप्रतीकङ्को सञ्चितागमहव्यवाः मरिदिं मानुषाणाम् अग्ने त्वामस्मद्यो मध्यमीवानग्ने अनग्नित्राभ्यमन्तपुष्टे पुनरस्मभ्यगं श्रीताय देवक्षा विश्वेभिरजेभिर्यजत्र ओम अग्ने त्वं पारायणव्यो अस्मान् स्वस्तिर्दुर्गाणि विश्वा भूच्चवृद्धे बहुदानपर्वे भवतोकायतनयाय संयोः प्रकारवो मनना वेच्यमान देवद्रेजं नयत देवयन्तः दक्षिणावाद्वाजने प्राच्येते हविर्पर्यन्तग्नये कृताचे ओम फल